ॐ त्र्यम्बकं यजामये सुगन्धिं पुष्टिवर्धनम् उर्वार्कमिव वन्दनात् मुख्योर्मुक्षीयमा अमृतात् ॐ शिवाय नमः महेश्वराय नमः शम्भवे नमः पिनाकिने नमः शशिशेखराय नमः वामदेवाय नमः विरूपाक्षाय नमः कवर्धिने नमः नीललोहिताय नमः शङ्कराय नमः ॐ शूलपाने नमः कट्वाङ्गिने नमः विष्णुवल्लभाय नमः शिवविष्टाय नमः अम्बिकानाथाय नमः श्रीकण्ठाय नमः भक्तवत्सलाय नमः भवाय नमः शर्वाय नमः तिलोकेशाय नमः ॐ श्रीकण्ठाय नमः शिवाप्रियाय नमः उग्राय नमः कपालिने नमः कामारये नमः अन्धकासुरसूदनाय नमः गङ्गाधराय नमः ललाटाक्षाय नमः कालकालाय नमः कृपानिधये नमः ॐ भीमाय नमः परशुवस्ताय नमः मृगपानये नमः जटाधराय नमः कैलासवासिने नमः कवचिने नमः कठोराय नमः त्रिपुरान्तकाय नमः वृषाङ्काय नमः वृषभारूढाय नमः ॐ भस्मोधूलितविग्रहाय नमः सामप्रियाय नमः स्वरमयाय नमः त्रयीमूर्तये नमः अनीश्वराय नमः सर्वज्ञाय नमः परमात्मने नमः सोमसूर्याग्निलोचनाय नमः अविशे नमः यज्ञमयाय नमः ॐ सोमाय नमः पञ्चवक्त्राय नमः सदाशिवाय नमः विश्वेश्वराय नमः वीरभद्राय नमः गणनाथाय नमः प्रजापतये नमः हिरण्यरेतसे नमः दुर्दर्शाय नमः गिरीशाय नमः ॐ गिरिशाय नमः अनगाय नमः भुजङ्गभूषणाय नमः भर्गाय नमः गिरिधन्वने नमः गिरिप्रियाय नमः कृत्तिवाससे नमः पुरारातये नमः भगवते नमः प्रमादिपाय नमः प्रमादादिपाय नमः ॐ मृत्युञ्जयाय नमः सूक्ष्मतनवे नमः जगद्व्यापिने नमः जगद्गुरवे नमः व्योमकेशाय नमः महासेनजनकाय नमः चारुविक्रमाय नमः रुद्राय नमः भूतपदये नमः स्थानवे नमः ॐ ओम...